पद्मपुष्पप्रदाता वेदायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः सम्प्राप्तकाले कलियुगसमये नीलमेघञ्चनाभौ प्रद्योतस्यष्टिकर्ता परमरमदनः पातु मां नारसिंहः ॐ नाथाग्रं तेजगण्डं परबलमदनं भक्तकेलोरहारं वज्रं दंष्ट्राकराहं परिमितगणनष्टोडशोऽजाग्निराजः वीर्यं पिङ्गलाक्षं भुकुटितनमुखं केशकेशार्धभागं वन्दे भीमाट्टः समुद्रिभुवनविजयः पातु मां नारसिंहः ॐ भावद्वन्द्वं दरिद्र्यान् तटतरविपुलं मेरुमध्याह्वरेतं नाभिं ब्रह्माण्डसिंहोः तं समेतः चक्रं तस्य वाहं कुलिशनखमुखं चन्द्रसूर्याग्निनेत्रं चक्रं वह्नश्च विद्युत्सुरगणविजयः पातु मां नारसिंहः ॐ घोरं भीमं महाग्रं स्फटिककुटिलता भीमपालं बलाक्षं क्षोर्ध्वं केशं प्रलेशजमतं वज्रदंष्ट्राकराळं परिकटतदा शूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः ॐ गोगन्धं धारणान्तं वनवरभिपीठं भरिम्भोरिडम्भं डिम्भोडिम्भं डिम्भं दहमपि दहमजलतं पदं प्रयस्तिलं कुङ्कुमाङ्कुङ्कुमाङ्कं विद्येवं नारसिंहं वाहतिककुभतः पातु मां नारसिंहः ॐ भो प्रद्भो प्रद्भुजङ्गं मकरगणगण प्रज्वलज्वालमालं खर्जन्तं खर्जखर्जं खसगजगजं खर्जखर्जं जगन्तं भागं भोगभागं गगगगहनौ कत्रवज्जुग्रगन्धं स्वच्छं पुच्छं स्वगच्छं स्वजनहितकरः पातु मां नारसिंहः धं धङ्कारकारं जगमतिजननं दानरूपं दकारं हं हं हंसस्वरूपम् अयस्तगवं भट्टहासं विवेशं वं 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 वाजवेगं सुरवनविनुतं वामनाक्षं सुरेशं लं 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 ललिताक्षं नखगणविजयः पातु मां नारसिंहः ॐ नारसिंहाय स्वाहा ॐ दृष्टा नारसिंहं विकृतकमलं धैष्ठिरं पिण्डाक्षं स्निग्धवर्णं जितवद्गुर्यः कुञ्चिदाग्रोग्रवेदः हिदानि दानहेन्द्र सुरभैरदशक्तिर्मत्तहस्तं नाशास्यं किं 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 कमेत